ॐ अस्य आदित्यहृदयस्तोत्रस्यागस्त्य ऋषिः अनुष्टुप् छन्दः आदित्यहृदय भूतो भगवान् ब्रह्मा देवता निरस्ताशेष विघ्नतया कराग्रे वसते लक्ष्मी करमूले सरस्वती करमध्ये तु गोविन्द प्रभाते करदर्शनम् समुद्रवसने देवी पर्वतश्चनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्श क्षमक्षमे वसुदेवसुतं देवं कंसचारूणमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते। राम राम महाबाह शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्राचिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टामार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरः। સંસ્કાર, શિસ્ત અને શિક્ષણનો સમન્વય કરતી ગાંધીનગરની શ્રેષ્ઠ સંસ્થા એટલે વિદ્યારાજકુમાર છાત્રાલય. અહીંયા માત્ર વિદ્યાર્થી નહીં પરંતુ ભારતનું ભવિષ્ય ઘડાય છે. આપના બાળકના સર્વાંગી વિકાસ માટે આપનું હાર્દિક સ્વાગત છે. પહેલાં તે પહેલાંના ધોરણે પ્રવેશ ચાલુ છે, તો પછી રાહ શાની જોવો છો? સ્ક્રીન પર દેખાતા નંબર પર આજે જ સંપર્ક કરો.